श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। नवदिल्ल्यां भारत न्यूजीलैंड देशौ ऐतिहासिकं मुक्त व्यापार समन्वये हस्ताक्षरं कृतवन्तौ। वाणिज्य उद्योग मन्त्रिणः पीयूष गोयलस्य न्यूजीलैंड देशस्य वाणिज्य मन्त्रिणः टॉड मैक्ले वर्यस्य च उपस्थितौ मध्ये सन्धेः औपचारिकता अभवत्। डिसेम्बर मासे अन्तिमीकृतः अयं सन्धिः भारतीय निर्यातानां सर्वासु प्रशुल्करेखासु 100% यावत् शुल्कमुक्तं प्रवेशं प्रददाति। तथैव विभिन्नेषु सेवाक्षेत्रेषु यथा शिक्षायां, स्वास्थ्यसेवायां, गतिशीलतायां निवेशे च अवसरान् उद्घाटयति। न्यूजीलैंड देशः अपि भारते वृद्धिं नवान्वेषणम् उद्योगान् च समर्थयितुं 20 बिलियन US डॉलर मितस्य दीर्घकालिकं निवेशं कर्तुं स्वीकृतिः प्रदत्तवान्। दुग्ध व्यवसायः, कृषिः इत्यादीनि संवेदनशीलक्षेत्राणि संरक्षितानि एव सन्ति। एकस्मिन् सन्देशे प्रधानमन्त्री श्री मोदी उक्तवान् यत् अयं सन्धिः भारतस्य वैश्विकसहभागितायाम् ऐतिहासिकं सोपानं निर्दिशति, तथा च कृषकाणां, यूनाम्, उद्यमशीलानां तथा MSME इत्येतेषां कृते नूतनानाम् अवसराणां सर्जनं करिष्यति। न्यूजीलैंड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः अपि एनं व्यवहारं विशालः अवसरत्वेन वर्णितवान्, येन अग्रिमे दशके निर्यातस्य विविधीकरणे, व्यापारस्य संवर्धने च साहाय्यं भविष्यति। कार्यक्रमे भाषमाणः श्री गोयलः अवदत् यत् FTA इतीदं 9 मासेषु एव सम्पन्नं, यत् दृढं परस्परविश्वासं प्रतिबिम्बयति। श्री गोयलेन उक्तं यत् भारतस्य विकसितराष्ट्रस्य लक्ष्यं प्रति एतत् महत्त्वपूर्णं सोपानम् अस्ति इति। पश्चिम बंगाल राज्ये विधानसभा निर्वाचनस्य द्वितीय अन्तिमचरणाय प्रचाराभियानं ह्यः सम्पन्नम्। अस्मिन् चरणे बुधवासरे 8 निर्वाचनमण्डलेषु आहत्य 241 आसनानां कृते मतदानं भविष्यति। एतेषु मण्डलेषु कोलकाता उत्तरं, कोलकाता दक्षिणं, हावड़ा, नादिया उत्तर 24 परगना, दक्षिण 24 परगना, हुगली, पूर्व वर्धमानः च अस्ति। सर्वेषां प्रमुखानां दलानां नेतारः मतदातॄन् आकृष्टुम् अन्तिमं प्रयासं कुर्वन्तः सन्ति। प्रधानमन्त्री तथा भाजपेति दलस्य वरिष्ठः नेता नरेंद्र मोदी च बैरकपुरे निर्वाचन समारोहं संबोधितवान्। सः अवदत् यत् भाजपेति दलस्य पश्चिमबङ्गस्य सुरक्षा अवसरान् प्रामाणिकं शासनं च सुनिश्चितुं करिष्यति। श्री मोदिना आरोपितं यत् अस्मिन् TMC दलं पूर्णतया विफलः अभवत् इति। प्रधानमन्त्री नरेंद्र मोदी ह्यः सिक्किम राज्यस्य द्विदिवसीय यात्रायाम् अस्ति। सः ह्यः गंगकोट नगरे एकस्मिन् पथ प्रदर्शने भागं भजितवान्। तेन सह राज्यस्य मुख्यमन्त्री प्रेम सिंह तमाङ्गः, राज्य भाजपा अध्यक्षः DR थापा च उपस्थितौ आस्ताम्। अद्य प्रधानमन्त्री गंगकोट नगरस्य आर्किडेरियम इत्यस्य गमिष्यति, यत्र राज्यस्य पारिस्थितिक पुष्प परम्परां प्रदर्शयितुं विश्वस्तरीय आर्किड अनुभव केन्द्रम् अस्ति। सः पल्जोर क्रीडाङ्गणे सिक्किम राज्यस्य 500तमस्य राज्योत्सव उत्सवस्य समारोहे अपि भागं ग्रहीष्यति। अस्मिन् अवसरे श्री मोदी सम्पूर्णे राज्ये 400 कोटि रूप्यकाणां बहुविध विकास परियोजनानाम् उद्घाटनं, शिलान्यासं, लोकार्पणं च करिष्यति। भारतस्य सर्वोच्च न्यायालयेन ह्यः एकस्याः महिला अधिवक्तायाः उपरि तस्याः पतिना कृत क्रूरतया उत्पीडनेन स्वयमेव अवधानं स्वीकृतं। 3 चिकित्सालयाः तस्याः आपत्कालिक उपचारं निराकृतवन्तः इति आरोपस्य अन्वेषणाय आदेशाः अपि प्रदत्ताः। राज्यसभायां भाजपेति दलस्य संसदानां संख्या 13+100 यावत् वर्धिता। केन्द्रीय संसदीय कार्यमन्त्री किरण रिजिजू ह्यः सामाजिक पटले सूचितवान् यत् उच्चसदनस्य अध्यक्षः CP राधाकृष्णन् वर्यः
आम आदमी दलस्य 7 सदस्यानां विलीनीकरणं स्वीकृतवान्। सांसदेषु राघव चड्डा, डॉक्टर अशोक कुमार मित्तलः, संदीप पाठकः, स्वाति मालीवालः, हरभजन सिंहः च सन्ति। विलीनानन्तरम् उच्चसभायाम् आम आदमी दलस्य संसदानां संख्या अधुना 3 एव अभवत्। भारत ऋतुविज्ञान विभागेन IMD इत्यनेन हरियाणा, चंडीगढ़, मध्य प्रदेश, पंजाब, राजस्थान, उत्तर प्रदेश, बिहार, छत्तीसगढ़, गुजरात, विदर्भ प्रदेशेषु उष्णतरङ्गस्य पूर्वानुमानं प्रकटितम्। राष्ट्रिय राजधान्यां पृथक् पृथक् स्थानेषु अपि एतादृशेः स्थितेः अपेक्षिता अस्ति। ह्यः अद्य दिल्ली, हरियाणा, चंडीगढ़, छत्तीसगढ़, पश्चिम मध्य प्रदेशेषु अपि रात्रौ उष्णस्थितिः भविष्यति इति विभागेन पूर्वानुमानितम्। इति वार्ताः। धन्यवादाः।